हरिः ॐ मा इदं विष्णुरविचकरमेतरेथानि दधे पदं मा समूढमस्यापाग्निसूरे स्वाहा बृहस्पते अतियादरजो अरेहाद्यो मदविभा तिकरातो मज्जनेखो जद्देदायच्छावास अरेतपराजा ततत् समासुतरवेणान्धेहि चितराम्मा महायोगपीठे तटे भीमरथ्याम् वरं पुण्डिरैकाय धातुं मुनीन्द्रैः समागत्य तिष्ठं तमानन्दकन्दम् परब्रह्मलिङ्गं भजे पाण्डुरङ्गं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे ध्यानावाहनं समर्पयामि विलेपनार्थे चन्दनं त्वाङ्गन्धर्वाघणस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजाप्युतवान्यक्षमादमुच्यत चन्दनं समर्पयामि चन्दनोस्य परे अक्षदान् समर्पयामि अहिरिव भोगैः प्रजेति बाहुञ्जियाया हेतिं परिबाधमानः हस्तगणोऽप्यशवाप्ययूरान् पितवान् पुमान् पुमाग्निसां दरिपातु पिशवतः हलित्रा कुङ्कुमपरिमलद्रव्याणि समर्पयामि ऋतुकालोद्भवति पुष्पं माल्यादीनि सुगन्धीनि मालतयादेन वयप्रभो मया ऋतानि पूजार्थं वृषपाणिं प्रतिगृह्यताम् ऋतुकालोद्भवति पुष्पं समर्पयामि सायङ्काले उपहारनैवेद्यं निवेदयामि।